द्वितीयस्कन्धः अथैकविंशोऽध्यायः 21st chapter विदुरौवाच स्वायम्भुवस्य च मनोः वंशः परमसम्मतः कथ्यता भगवन्यत्र मैथुनेनैधिरे प्रजाः प्रियव्रतोत्तानपादौ सुतौ स्वायम्भुवस्य वै यथा धर्मं जुगुपतुः सप्तद्वीपवतीं महीं तस्य वै दुहिता ब्रह्मन् देवहूतीति विश्रुता पत्नी प्रजापतेरुक्ता कर्दमस्य त्वया नघ तस्यां स वै महायोगी युक्तायां योगलक्षणैः ससर्ज कथिधा वीर्यं तन्मे शुश्रूषवे वद रुचिर्यो भगवान् ब्रह्मन् दक्षो वा ब्रह्मणः सुतः यथा ससर्ज भूतानि लब्ध्वा भार्यां च मानवी मैत्रेय उवाच प्रजासृजेति भगवान् कर्दमो ब्रह्मणोदितः सरस्वत्यां तपस्तेपे सहस्राणां समादश ततः समाधियुक्तेन क्रियायोगेन कर्दमः सम्प्रपेदे हरिं भक्त्या प्रपन्नवरदासुषं तावत् प्रसन्नो भगवान् पुष्कराक्षकृते युगे दर्शयामास तं क्षत्तः शाब्दं ब्रह्म दधद्वपुः सदं विरजमर्काभं सितपद्मोत्पलस्रजं स्निग्धनीलालकव्रात वक्त्राब्जं विरजोम्बरं किरीटिनं कुण्डलिनं शङ्खचक्रगदाधरं श्वेतोत्पलक्रीडनकं मनस्पर्शस्मितेक्षणं विन्यस्तचरणाम्बोजम् अंसदेशे गरुत्मदः दृष्ट्वा खेवस्थितं वक्षश्रियं कौस्तुभकन्धरं जातहर्षोपतन्मूर्ध्ना क्षितौ लब्धमनोरथः गीर्भिस्तो अभ्यगृणात् प्रीतिसो अभावात्मा कृताञ्जलिः ऋषिरुवाच दुष्टं वदाध्या किल सत्वराशेः सांसिध्यमक्ष्णोस्तव दर्शनान्नः यद्दर्शनं जन्मभिरीड्य सद्भिः आशासते योगिनो रूढयोगाः ये मायया ते हतमेधसः त्वत्पादारविन्दं भवसिन्धुपोतम् उपासते कामलवायतेषां राशीशकामानि रयेऽपि ये स्युः तथा स चाहं परिवोढुकामः समानशीलां गृहमेधधेनुम् उपेयिवान्मूलमशेषमूलं दुराशयः कामदुघङ्ग्रिपस्य प्रजापतेस्ते वचसाधीशतन्त्या लोकः किलायं कामहतोऽनुबद्धः अहं च लोकान् गतो वहामि बलिं च शुक्ल अनिमिषाय तुभ्यं लोकांश्च लोकानुगतान् पशूंश्च हित्वा श्रितास्ते चरनाथपत्रं परस्परं त्वद्गुणवादसीदुपीयूषनिर्यापितदेहधर्माः न ते अजराक्षभ्रमिः आयुरेषां त्रयोदशारं 300 षष्टिपर्व षण्णेम्यनन्तच्छदि यत्रिनाभि करालस्रोतो जगदाच्छिद्य धावत् एकस्वयं सञ्जगदस्य शिक्षया अद्वितीयया आत्मन् अधियोगमायया सृजस्यदस्पासि पुनर्ग्रसिष्यसे यथोर्ननाभिः भगवन् स्वशक्तिभिः
नैतद्वदाधीशपदं तवेप्सितं यन्माययानस्तनुषे भूतसूक्ष्मम् अनुग्रहायास्त्वपि यर्हि मायया लसत्तुलस्या तनुवा विलक्षितः तं त्वानुभूत्योपरदक्रियार्थं स्वमायया वर्तितलोकतन्त्रं नमाम्यभीक्ष्णं नमनीयपादसरोजमल्पीयसि कामवर्षम् ऋषिरुवाच इत्यव्यलीकं प्रणुतोऽब्जनाभः तमाबभाषे वचसामृतेन सुपर्णपक्षोपरि रोचमानः प्रेमस्मितोद्वीक्षण विभ्रमद्भ्रूः श्रीभगवानुवाच विदित्वा तव चैत्यं मे पुरैव समयोजितत् यदर्थमात्मनियमैः त्वयैवाहं समर्चितः न वै जातुमृषैव स्यात् प्रजाध्यक्षः मदर्हणम् भवद्विदेषु अतितरां मयि सङ्गृभीतात्मना प्रजापतिसुतः सम्राट् मनुर्विख्यातमङ्गलः ब्रह्मावर्तं योऽधिवसन् शास्ति सप्तार्णवां मह्ये सचेह विप्रराजर्षिः महिष्या शतरूपया आयास्यति दिदृक्षुस्त्वां परश्वो धर्मकोविदः आत्मजामसितापाङ्गे वयशीलगुणान्विता मृगयन्तीं पतिं दास्यति अनुरूपायते प्रभो समाहितं ते हृदयं यत्रेमान् परिवत्सरान् सा त्वां ब्रह्मण्नृपवधूः काममाशु भजिष्यति यात आत्मभृतं वीर्यं नवरा प्रसविष्यति वीर्ये त्वदीये ऋषय आदास्यन्त्यञ्जसात्मनः त्वं च सम्यगनुष्ठाय निदेशं मे उषत्तमः मयि तीर्थीकृताशेषक्रियार्थो मां प्रपत्स्यसे कृत्वा दयां च जीवेषु दत्वा चाभयमात्मवान् मय्यात्मानं सह जगत् द्रक्ष्यस्य आत्मनि चापि मां सहायं स्वं शकलया त्वद्वीर्येण महामुने तव क्षेत्रे देवहूत्यां प्रणेष्ये तत्त्वसंहितां मैत्रेय उवाच एवं तमनुभाष्याथ भगवान् प्रत्यगक्षजः जगाम बिन्दुसरसः सरस्वत्या परिश्रितात् निरीक्षतस्तस्य ययौ अशेषसिद्धेश्वराभिष्टुत सिद्धमार्गः आकर्णयन् पत्ररथेन्द्रपक्षैः उच्चारितं स्तोमम् उदीर्णसाम अथ सम्प्रस्थिते शुक्ले कर्दमो भगवान् ऋषिः आस्ते स्पबिन्दुसरसे तं कालं प्रतिपालयन् मनुस्यन्दनमास्थाय शातकौम्बपरिच्छदम् आरोपस्वां दुहितरं सभार्यः पर्यटन्मह्ये तस्मिन् सुधन्वन्नहनिये भगवान् यत्समादिशत् उपायादाश्रमपदं मुने शान्तव्रतस्य तत् यस्मिन् भगवतो नेत्रान् न्यपतन्नश्रुबिन्दवः कृपया सम्परीतस्य प्रपन्ने अर्पितया भृशं तद्वै बिन्दुसरो नाम सरस्वत्या परिप्लुतं पुण्यं शिवामृतजलं महर्षिगणसेवितं पुण्यद्रुमलताजालैः कूजत्पुण्यमृगद्विजैः सर्वर्तुफलपुष्पाढ्यं वनराजिश्रियान्वितं मत्तद्विजगणैर्गुष्टं
मत्तभ्रमरविभ्रमं मत्तबर्हिनटाटोपम् आह्वयन्मत्तकोकिलं कदम्बचम्पकाशोक करञ्जबकुलासनैः कुन्दमन्दारकुटजैः चूतपोतैरलङ्कृतं कारण्डवैप्लवैर्हंसैः कुररैर्जलकुक्कुटैः सारसैः चक्रवाकैश्च चकोरैर्वल्गुकूजितं तथैव हरिणैक्रोडैः श्वाविद्गवयकुञ्जरैः गोपुच्छैर्हरिभिर्मर्कैः नकुलैर्नाभिभिर्वृतं प्रवेश्य तत्तीर्थवरम् आदिराजः सहात्मजः ददर्श मुनिमासीनं तस्मिन् हुत उदाशनं विद्योतमानं वपुषा तपसि उग्रयुजाचिरं नातिक्षामं भगवतः स्निग्धापाङ्गावलोकनात् तद्याहृतामृतकला पीयूषश्रवणेन च प्रांशुं पद्मपलाशाक्षं जटिलं क्षीरवाससम् उपसंश्रित्य मलिनं यदार्हणमसंस्कृतम् अतोटजमुपायातं हृदेवं प्रणतं पुरः सपर्यया पर्यगृह्णात् प्रतिनन्द्य अनुरूपया गृहीतार्हणमासीनं संयतं प्रीणयन् मुनिः स्मरन् भगवतादेशम् इत्याहस्लक्षणया गिरा नूनं चङ्क्रमणं देव सतां संरक्षणाय ते वधाय च असतां यस्त्वं हरे शक्तिर्हि पालिनी यो अर्केन्द्वग्नीन्द्रवायूनां यमधर्मप्रचेतसा रूपाणि स्थान आधत्से तस्मै शुक्लाय ते नमः नयदारथमस्थाय जैत्रं मणिगणार्पितं विस्फूर्जच्चण्डकोदण्डो रथेन त्रासयन्नघान् स्वसैन्यचरणक्षुण्णं वेपयन्मण्डलं भुवः विकर्षन् बृहतीं सेनां पर्यटन्स्यं शुभानिव तदैव सेतवः सर्वे वर्णाश्रमनिबन्धनाः भगवद्रचिता राजन् विद्येरन् बतदस्युभिः अधर्मश्च समेधेत लोलुपैर्व्यङ्कुशैर्निभिः शयाने त्वयि लोकोऽयं दस्युग्रस्तो विनश्यते अथापि पृच्छे त्वां वीर यदर्थं त्वमिहागतः तद्वयं निर्व्यलीकेन प्रतिपद्यामहे हृदा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे 21 अध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।